अथैकसप्ततितमः सर्गः। स्वबलम् व्यथितम् दृष्ट्वा तुमुलम् लोमहर्षणम् भ्रातॄंश्च निहतान् दृष्ट्वा शक्रतुल्यपराक्रमान् पितृव्यौ चापि सन्दृश्य समरे सन्निपातितौ युद्धोन्मत्तम् च मत्तम् च भ्रातरौ राक्षसोत्तमौ चुकोप च महातेजा ब्रह्मदत्तवरो युधि अतिकायोद्रिसङ्काशो देवदानवदर्पः सभास्करसहस्रस्य सङ्घातमिव भास्वरम् रथमारुह्य शक्रारिरभिदुद्राववानरान् स विस्फार्य तदा चापम् किरीटी मृष्टकुण्डलः नाम संश्रावयामास ननाद च महास्वनम् तेन सिंहप्रणादेन नाम विश्रावणेन च ज्याशब्देन च भीमेण त्रासयामास वानरान् ते दृष्ट्वा देहमाहात्म्यम् कुम्भकर्णोऽयमुत्थितः भयार्ता वानराः सर्वे संश्रयन्ते परस्परम् ते तस्य रूपमालोक्य यथा विष्णोस्त्रिविक्रमे भयाद्वानरयोधास्ते विद्रवन्ते ततस्ततः तेति कायम् समासाद्य वानरामूढचेतसः शरण्यम् शरणम् जग्मुर्लक्ष्मणाग्रजमाहवे ततोऽति कायम् काकुत्स्थो रथस्थम् पर्वतोपमम् ददर्श धन्विनम् दूराद्गर्जन्तम् कालमेघवत् स तम् दृष्ट्वा महाकायम् राघवस्तु सुविस्मितः वानरान् सान्त्वयित्वा च विभीषणमुवाचः कोऽसौ पर्वतसङ्काशो धनुष्मान् हरिलोचनः युक्ते हयसहस्रेण विशाले स्यन्दने स्थितः य एष निशितैः शूरैः सुतीक्ष्णैः प्रासतोमरैः अर्चिष्मद्भिर्वृतो भाति भूतैरिव महेश्वरः कालजिह्वा प्रकाशाभिर्य एषोऽभिविराजते आवृतो रथशक्तिभिर्विद्युद्भिरिवतो यदः धनूंषि चास्य सज्जानि हेमपृष्ठानि सर्वशः शोभयन्ति रथश्रेष्ठम् शक्रचापमिवाम्बरम् य एष रक्षः शार्दूलो रणभूमिम् विराजयन् अभ्येतिरथिनाम् श्रेष्ठो रथेनादित्यवर्चसा ध्वजशृङ्गप्रतिष्ठेन राहुणाभिविराजते सूर्यरश्मिप्रभैर्बाणैर्दिशो दश विराजयन् त्रिणतम् मेघनिर्ह्रादम् हेमपृष्ठमलङ्कृतम् शतक्रतुधनुः प्रख्यम् धनुश्चास्य विराजते सध्वजः सपताकश्च सानुकर्षो महारथः चतुस्सादिसमायुक्तो मेघस्तनितनिस्वनः विंशतिर्दश चाष्टौ च तूणास्य रथमास्थिताः कार्मुकाणि च भौमाणि ज्याश्च काञ्चन पिङ्गलाः द्वौ च खड्गी च पार्श्वस्थौ प्रदीप्तौ पार्श्वशोभितौ चतुर्हस्तत्सरुचितौ व्यक्तहस्तदशायतौ रक्तकण्ठगुणो धीरो महापर्वतसन्निभः कालः कालमहावक्त्रो मेघस्थ इव भास्करः काञ्चनाङ्गदनद्धाभ्याम् भुजाभ्यामेष शोभते शृङ्गाभ्यामिव तुङ्गाभ्याम् हिमवान् पर्वतोत्तमः कुण्डलाभ्यामुभाभ्याम् च भाति वक्त्रम् सुभीषणम् पुनर्वस्वन्तरगतम् परिपूर्णो निशाकरः आचक्ष्वमे महाबाहो त्वमेनम् राक्षसोत्तमम् यम् दृष्ट्वा वानराः सर्वे भयार्ता विद्रुता दिशः सपृष्टो राजपुत्रेण रामेणामिततेजसा आचचक्षे महातेजा राघवाय विभीषणः दशग्रीवो महातेजा राजा वैश्रवणानुजः भीमकर्मा महात्मा हि रावणो राक्षसेश्वरः तस्यासीद्वीर्यवान् पुत्रो रावणप्रतिमो बले वृद्धसेवी श्रुतिधरः सर्वास्त्रविदुषाम्बरः अश्वपृष्ठे नागपृष्ठे खड्गे धनुषि कर्षणे भेदे सान्त्वे च दाने च नये मन्त्रे च सम्मतः यस्य बाहुम् समाश्रित्य लङ्का भवति निर्भया तनयम् धान्यमालिन्या अतिकायमिमम् विदुः एतेनाराधितो ब्रह्मा तपसा भावितात्मना अस्त्राणि चाप्यवाप्तानि रिपवश्च पराजिताः
सुरासुरैरवध्यत्वम् दत्तमस्मै स्वयम्भुवा एतच्च कवचम् दिव्यम् रथश्चरविभास्वरः एतेन शतशो देवा दानवाश्च पराजिताः रक्षितानि च रक्षांसि यक्षाश्चापि निषूदिताः वज्रम् विष्टम्भितम् येन बाणैरिन्द्रस्य धीमता पाशः सलिलराजस्य युद्धे प्रतिहतस्तथा एषोऽतिकायो बलवान् राक्षसानामथर्षभः स रावणसुतो धीमान् देवदानवदर्पः तदस्मिन् क्रियताम् यत्नः क्षिप्रम् पुरुषपुङ्गवा पुरा वानरसैन्यानि क्षयम् नयति सायकैः ततोऽतिकायो बलवान् प्रविश्य हरिवाहिनीम् विस्फारयामास धनुर्ननाद च पुनः पुनः तम् भीमवपुषम् दृष्ट्वा रथस्थम् रथिनाम् वरम् अभिपेतुर्महात्मानः प्रधानायेव नौकसः कुमुदो द्विविदो मैन्दो नीलः शरभ एव च पादपैर्गिरिशृङ्गैश्च युगपत्समभिद्रवन् तेषाम् वृक्षांश्च शैलांश्च शरैः कनकभूषणैः अतिकायो महातेजाश्चिच्छेदास्त्रविदाम्बरः तांश्चैव सर्वान् सहरीन् छरैः सर्वायसैर्बली दिव्याधाभिमुखान् सङ्ख्ये भीमकायो निशाचरः तेऽर्दिता बाणवर्षेण भिन्नगात्राः पराजिताः न शेकुरतिकायस्य प्रतिकर्तुम् महाहवे तत्सैन्यम् हरिवीराणाम् त्रासयामास राक्षसः मृगयूथमिव क्रुद्धो हरिर्यौवनदर्पितः स राक्षसेन्द्रो हरियूथमध्ये नायुध्यमानम् निजघान कञ्चित् उत्पत्य रामम् स धनुः कलापी स गर्वितम् वाक्यमिदम् बभाषे रथे स्थितोऽहम् शरचापपाणिर्न प्राकृतम् कञ्चन योधयामि यस्यास्ति शक्तिर्व्यवसाय युक्तो ददातु मे शीघ्रमिहाद्य युद्धम् तत्तस्य वाक्यम् ब्रुवतो निशम्य चुकोपसौमित्रिरमित्रहन्ता अमृष्यमाणश्च समुत्पपात जग्राह चापम् च ततः स्मयित्वा क्रुद्धः सौमित्रिरुत्पत्य तूणादाक्षिप्य सायकम् पुरस्तादतिकायस्य विचकर्षमहद्धनुः पूरयन् समहीम् सर्वामाकाशम् सागरम् दिशः ज्याशब्दो लक्ष्मणस्योग्रस्त्रासयन् रजनीचरान् सौमित्रेश्चापनिर्घोषम् श्रुत्वा प्रतिभयम् तदा विसिस्मिये महातेजा राक्षसेन्द्रात्मजो बली तदातिकायः कुपितो दृष्ट्वा लक्ष्मणमुत्थितम् आदाय निशितम् बाणमिदम् वचनमब्रवीत् बालस्त्वमसि सौमित्रे विक्रमेष्वविचक्षणः गच्छ किम् कालसङ्काशम् माम् योधयितुमिच्छसि न हि मद्बाहुसृष्टाणाम् बाणानाम् हिमवानपि सोढुमुत्सहते वेगमन्तरिक्षमथो मही सुखप्रसुप्तम् कालाग्निम् विबोधयितुमिच्छसि न्यस्य चापम् निवर्तस्व प्राणान्न जहि मद्गतः अथवा त्वम् प्रतिस्तब्धो न निवर्तितुमिच्छसि तिष्ठ प्राणान् परित्यज्य गमिष्यसि यमक्षयम् पश्य मे निशितान् बाणान् रिपुदर्पनिषूदनान् ईश्वरायुधसङ्काशान् स्तप्तकाञ्चनभूषणान् एष ते सर्पसङ्काशो बाणः पास्यति शोणितम् मृगराज इव क्रुद्धो नागराजस्य शोणितम् इत्येवमुक्त्वा सङ्क्रुद्धः शरम् धनुषि सन्दधे श्रुत्वातिकायस्य वचः सरोषम् सगर्वितम् संयति राजपुत्रः स सञ्चुकोपातिबलो मनस्वी उवाच वाक्यम् च ततो महार्थम् न वाक्यमात्रेण भवान् प्रधानो न कथनात् सत्पुरुषा भवन्ति मयि स्थिते धन्विनि बाणपाणौ निदर्शयस्वात्मबलम् दुरात्मन् कर्मणा सूचयात्मानम् न विकथितुमर्हसि पौरुषेण तु यो युक्तः स तु शूर इति स्मृतः सर्वायुधसमायुक्तो धन्वी त्वम् रथमास्थितः शरैर्वा यदि वाप्यस्त्रैर्दर्शयस्व पराक्रमम् ततः शिरस्ते निशितैः पातयिष्याम्यहम् शरैः मारुतः कालसम्पक्वम् वृन्तात् तालफलम् यथा
अद्य ते मामका बाणास्तप्तकाञ्चनभूषणाः पास्यन्ति रुधिरङ्गात्राद्बाणशल्यान्तरोत्थितम् बालोऽयमिति विज्ञाय न चावज्ञातुमर्हसि बालो वा यदि वा वृद्धो मृत्युम् जानीहि संयुगे बालेन विष्णुना लोकास्त्रयः क्रान्तास्त्रिविक्रमैः लक्ष्मणस्य वचः श्रुत्वा हेतुमत्परमार्थवत् अतिकायः प्रचुक्रोधबाणम् चोत्तममाददे ततो विद्याधरा भूता देवा दैत्या महर्षयः गुह्यकाश्च महात्मानस्तद्युद्धम् द्रष्टुमागमन् ततोऽतिकायः कुपितश्चापमारोप्य सायकम् लक्ष्मणाय प्रचिक्षेप संक्षिपन्निव चाम्बरम् तमापतन्तम् निशितम् शरमाशीविषोपमम् अर्धचन्द्रेण चिच्छेद लक्ष्मणः परवीरः तम् निकृत्तम् शरम् दृष्ट्वा कृत्तभोगमिवोरगम् अतिकायो भृशम् क्रुद्धः पञ्चबाणान् समादधे ताञ्छरान् सम्प्रचिक्षेप लक्ष्मणाय निशाचरः तानप्राप्ताञ्छितैर्बाणैश्चिच्छेद भरतानुजः सताञ्छित्वा शितैर्बाणैर्लक्ष्मणः परवीरः आददे निशितम् बाणम् ज्वलन्तमिव तेजसा तमादाय धनुश्रेष्ठे योजयामास लक्ष्मणः विचकर्ष च वेगेन विससर्ज च सायकम् पूर्णायत विसृष्टेन शरेण नतपर्वणा ललाटे राक्षसः श्रेष्ठमाजघान स वीर्यवान् स ललाटे शरोमग्नस्तस्य भीमस्य रक्षसः ददृशे शोणितेनाक्तः पन्नगेन्द्र इवाचले राक्षसः प्रचकम्पेऽथ लक्ष्मणेषु प्रपीडितः रुद्रबाणहतम् घोरम् यथा त्रिपुरगोपुरम् चिन्तयामास चाश्वस्य विमृश्य च महाबलः साधुबाणनिपातेन श्लाघनीयोऽसि मे रिपुः विधायैवम् विदार्यास्यम् विनम्य च महाभुजौ सरथोपस्थमास्थाय रथेन प्रचचारः एकम् त्रीन् पञ्च सप्तेति सायकान् राक्षसर्षभः आददे सन्दधे चापि विचकर्षोत्ससर्ज च ते बाणाः कालसङ्काशा राक्षसेन्द्रधनुश्च्युताः हेमपुङ्खारविप्रख्याश्चक्रुर्दीप्तमिवाम्बरम् ततस्तान् राक्षसोत्सृष्टान् छरौघान् राघवानुजः असम्भ्रान्तः प्रचिच्छेद निशितैर्बहुभिः शरैः ताञ्छरान्युधि सम्प्रेक्ष्य निकृत्तान् रावणात्मजः चुकोपत्रिदशेन्द्रारिर्जग्राह निशितम् शरम् ससन्धाय महातेजास्तम् बाणम् सहसोत्सृजत् तेन सौमित्रिमायान्तमाजघानस्तनान्तरे अतिकायेन सौमित्र्यस्ताडितो युधि वक्षसि शुस्रावरुधिरम् तीव्रम् मदम् मत्त इव द्विपः सचकार तदात्मानम् विशल्यम् सहसा विभुः जग्राह च शरम् तीक्ष्णमस्त्रेणापि समाददे आग्नेयेन तदास्त्रेण योजयामास सायकम् स जज्ज्वाल तदा बाणो धनुष्यस्य महात्मनः अतिकायोऽति तेजस्वी रौद्रमस्त्रम् समाददे तेन बाणम् भुजङ्गाभम् हेमपुङ्खमयोजयत् तदस्त्रम् ज्वलितम् घोरम् लक्ष्मणः शरमाहितम् अतिकायाय चिक्षेप कालदण्डमिवान्तकः आग्नेयास्त्राभिसंयुक्तम् दृष्ट्वा बाणम् निशाचरः उत्ससर्ज तदा बाणम् रौद्रम् सूर्यास्त्रयोजितम् तावुभावम्बरे बाणावन्योन्यमभिजघ्नतुः तेजसा सम्प्रदीप्ताग्नौ क्रुद्धाविव भुजङ्गमौ तावन्योन्यम् विनिर्दह्य पेततुः पृथिवीतले निरर्चिषौ भस्मकृतौ न भ्राजेते शरोत्तमौ तावुभौ दीप्यमानौ स्म न भ्राजेते महीतले ततोऽतिकायः सङ्क्रुद्धस्त्वाष्ट्रमैषीकमुत्सृजत् ततश्चिच्छेद सौमित्रिरस्त्रमैन्द्रेण वीर्यवान् ऐषीकम् निहतम् दृष्ट्वा कुमारो रावणात्मजः याम्येनास्त्रेण सङ्क्रुद्धो योजयामास सायकम् ततस्तदस्त्रम् चिक्षेप लक्ष्मणाय निशाचरः
वायव्येन तदस्त्रेण निजघान स लक्ष्मणः अथैनम् शरधाराभिर्धाराभिरिवतो यदः अभ्यवर्षत सङ्क्रुद्धो लक्ष्मणो रावणात्मजम् तेति कायम् समासाद्य कवचे वज्रभूषिते भग्नाग्रशल्याः सहसा पेतुर्बाणा महीतले तान्मोघानभिसम्प्रेक्ष्य लक्ष्मणः परवीरः अभ्यवर्षत बाणानाम् सहस्रेण महायशाः सवृष्यमाणो बाणौघैरतिकायो महाबलः अवध्यकवचः सङ्ख्ये राक्षसो नैव विव्यथे शरम् चाशीविषाकारम् लक्ष्मणाय व्यपासृजत् स तेन विद्धः सौमित्रिर्मर्मदेशे शरेणः मुहूर्तमात्रम् निःसंज्ञो ह्यभवच्छत्रुतापनः ततः सञ्ज्ञामुपालभ्य चतुर्भ्यः सायकोत्तमैः निजघानहयान् सङ्ख्ये सारथिम् च महाबलः ध्वजस्योन्मथनम् कृत्वा शरवर्षैररिन्दमः असम्भ्रान्तः स सौमित्रिस्ताञ्छरानभिलक्षितान् मुमोच लक्ष्मणो बाणान् वधार्थम् तस्य रक्षसः न शशाकरुजम् कर्तुम् युधितस्य नरोत्तमः अथैनमभ्युपागम्य वायुर्वाक्यमुवाचः ब्रह्मदत्तवरो ह्येष अवध्यकवचावृतः ब्राह्मेणास्त्रेण भिन्ध्येन मेष वध्यो हि नान्यथा अवध्य एष ह्यन्येषामस्त्राणाम् कवची बली ततस्तु वायोर्वचनम् निशम्य सौमित्रिरिन्द्रप्रतिमानवीर्यः समादधे बाणमथोऽग्रवेगम् तद्ब्राह्ममस्त्रम् सहसा नियुज्य तस्मिन्वरास्त्रे तु नियुज्यमाने सौमित्रिणा बाणवरेशिताग्रे दिशश्च चन्द्रार्कमहाग्रहाश्च नभश्च तत्रासररासचोर्वी तम् ब्रह्मणोऽस्त्रेण नियुज्य चापे शरम् सपुङ्खम् यमदूतकल्पम् सौमित्रिरिन्द्रारिसुतस्य तस्य ससर्ज बाणम् युधि वज्रकल्पम् तम् लक्ष्मणोत्सृष्टविवृद्धवेगम् समापतम् तम् श्वसनोऽग्रवेगम् सुपर्णवज्रोत्तमचित्रपुङ्खम् तदादिकायः समरे ददर्श तम् प्रेक्षमाणः सहसातिकायो जघाणबाणैर्निशितैरनेकैः ससायकस्तस्य सुपर्णवेगस्तथातिवेगेन जगाम पार्श्वम् तमागतम् प्रेक्ष्य तदातिकायो बाणम् प्रदीप्तान्तककालकल्पम् जघानशक्त्युष्टिगदाकुठारैः शूलैः शरैश्चाप्यविपन्नचेष्टः तान्यायुधान्यद्भुतविग्रहाणि मोघानि कृत्वा स शरोऽग्निदीप्तः प्रगृह्य तस्यैव किरीटजुष्टम् तदातिकायस्य शिरोजहार तच्छिरः स शिरस्त्राणम् लक्ष्मणेषु प्रमर्दितम् पपात सहसा भूमौ शृङ्गम् हिमवतो यथा तम् भूमौ पतितम् दृष्ट्वा विक्षिप्ताम्बरभूषणम् बभूवुर्व्यथिताः सर्वे हतशेषा निशाचराः ते विषण्णमुखादीनाः प्रहारजनितश्रमाः विनेदुरुच्चैर्बहवः सहसा विस्वरैः स्वरैः ततस्तत्परितम् याता निरपेक्षा निशाचराः पुरीमभिमुखा भीता द्रवन्तो नायके हते प्रहर्षयुक्ता बहवस्तु वानराः प्रफुल्लपद्मप्रतिमाननास्तदा अपूजयन् लक्ष्मणमिष्टभागिनम् हते रिपौ भीमबले दुरासदे अतिबलमतिकायमभ्रकल्पम् युधि विनिपात्य स लक्ष्मणः प्रहृष्टः त्वरितमथ तदा स रामपार्श्वम् कपिनिवहैश्च सुपूजितो जगाम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 170तमः सर्गः।